यास्तन्वोरुद्रणे लिखा मानसो वेदनये वानायुर्विहारो गरुडमानोर्वे पुरे लिखा मानो वीरान्नुरभाविनो मरीरिकर्मन्ता सदन्वाहवाये नमो हिरण्यवाये वीरान्येति सात्वपतये नमो नमो विषेभ्यो हरिकेशेभ्यः पशूनापतये नमो नमः हरिकेशायो भवितये पुष्टानां पतये नमो नमो पुरुषाय गादिने नानां पतये नमो नमो भगवते जगतां पतये नमो नमो रुद्राय तथायिने क्षेत्राणां पतये नमो नमो सूताय दीपनानां पतये नमो नमो रोहिताय पतये वृक्षाणां पतये नमो नमो भुवन्तये पारिवस्विहायोगदीनां पतये नमो नमो मन्त्रिणे पारिजाय कक्षाणां पतये नमो नमः उच्चैर्गोकाय कन्दयके पत्नीनां पतये नमो नमः कृष्णाय तया दावते सर्वाणां पतये नमो नमः सहमानाय निव्याधिनाभ्यादिनीनां पतये नमो नमः निखङ्गिने ककुभायस्तेनानां पतये नमो नमः निजेरवे परिचरायारण्यानां पतये नमो नमो वञ्चते परिवञ्चते स्थातूनां पतये नमो नमो निखङ्गिने कुलिमते तस्काराणां पतये नमो नमः श्रीकाभ्यो श्रीभूसद्भ्यो मुष्टतां पतये नमो नमः श्रीमद्भ्यो दत्तञ्चारभ्यो विद्विन्तानां पतये नमः नमः श्रीगिरिचराय कुलञ्चानां पतये नमो नमः इगुभ्यो धन्वाभ्यशवो नमो नमः आतन्वानेभ्यः प्रतिदधानेभ्यशवो नमो नमः आगच्छतभ्यो सतभ्यशवो नमो नमो पिस्तिजतभ्यो पितिजतभ्यशवो नमो नमः स्वपतिभ्यो जागृद्भ्यशवो नमो नमः शयानेभ्यः आसीनेभ्यशवो नमो नमः तिष्ठभ्यो धावद्भ्यशवो नमो नमः सभाभ्यः सभापतिभ्यशवो नमो नमो श्रेभ्यो सभापतिभ्यशवो नमो नमः आप्याधिनेभ्यो केवलयन्तेभ्यशवो नमो नमः उगडाभिस्त्रिगुहादिभ्यशवो नमो नमो गणेभ्यो गणपतिभ्यशवो नमो नमो प्रातेभ्यो प्रातपतिभ्यशवो नमो नमो गित्तेभ्यो गित्तपतिभ्यशवो नमो नमो विरूपेभ्यो पुष्परूपेभ्यशवो नमो नमः सेनाभ्यः सेनानिभ्यशवो नमो नमो रथिभ्यो अरथेभ्यशवो नमो नमः क्षत्रिभ्यः सङ्ग्रहीतभ्यशवो नमो नमो महद्भ्यो अर्भकेभ्यशवो नमः नमस्तक्षभ्यो रथकारेभ्यशवो नमो नमः कुलालेभ्यः कन्मारेभ्यशवो नमो नमो निधालेभ्यः पुष्टिभ्यशवो नमो नमः स्वादिभ्यो मृगैभ्यशवो नमो नमः स्वाभादिभ्यशवो नमो नमो भवाय च रुद्राय च नमः सर्पाय च पशुपतये च नमो नीलग्रीवाय च सीतिकण्ठाय च नमः कपर्दिने च गुप्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशयाय च शिपिविष्टाय च नमो श्रीदुष्टमाय च कुमते च नमो शिवाय च वामनाय च नमो प्रियते च परिकीयते च नमो वृद्धाय च सवृद्धे च नमो ज्ञाय च प्रथमाय च नमः आसवे च जिराय च नमः शीघ्राय च शीघ्राय च नमः
पूर्ण्याय च वसवन्याय च नमो नादेयाय च द्वितीयाय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च पगल्भाय च नमो धरण्याय च बुद्ध्याय च नमः सोभ्याय च प्रतिसज्जाय च नमो जाम्याय च क्षेम्याय च नमः श्लोक्याय च वसान्याय च नमः उत्पलजाय च कल्याय च नमो सन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः शुभेनाय च शूरताय च नमः शूराय च वभेदिने च नमो बिल्बिने च कवचिने च नमो कर्मिणे च परुतिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो कृष्णवे च प्रवेशाय च नमो निखङ्गिने च बुद्धिमते च नमस्तीक्षणे कवे च युधिरे च नमः स्वात्युधाय च सुधन्वने च नमः श्रुयाय च पृथ्याय च नमः कात्याय च नित्याय च नमः तुल्याय च सरस्याय च नमो नादेयाय च वैशन्ताय च नमः गोप्याय च वृत्याय च नमो वेद्याय च तप्याय च नमो ज्ञेयाय च द्वितीयाय च नमो प्रज्ञाय च वृत्याय च नमो वाद्याय च रेख्याय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमः साम्राय च रुणाय च नमः शम्भवे च पशुपतये च नमः उदराय च भीमाय च नमो देवदाय च दुर्वेदाय च नमो मनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्काराय नमः शम्भवाय च मयोभवाय च नमः शङ्कराय च वयस्कराय च नमः